अथ काण्डसंहितायां सप्तविंशोऽध्यायः ॐ शादन्दद्भिरवकान्दन्तमूलैर्मृदम्बस्यैस्तेकान्दग्रष्टाभ्याग्नेसरस्वत्या अग्रजिह्वन् जिह्वायावुत्सागम् अवक्रन्देन तालुवा जग्मेहनुभ्यामपरास्येन वृषणमाण्डाभ्याम् आदित्यान् स्मश्रोभिः पन्थानं भ्रोभ्यां द्यावा पृथिवीवर्तोभ्यां विद्युतं कनीनकाभ्याम् शुक्लाय स्वाहा कृष्णाय स्वाहा पार्याणि पक्ष्माण्यपार्याणि क्षरो पार्याणि पक्ष्माणि पार्याणि क्षवाः वातं प्राणेन पानेन नासिके उपयाममधरेण उष्ट्रेण सदुत्तरेण प्रकाशेनान्तरमनोकाशेन बाह्यन्निवेष्पं मूर्ध्नास्तनयत्नन्यर्बाधेनाशनिं मस्तिष्केन विद्युतं कनीनकाभ्यां कर्णाभ्याग्रश्रोत्रग्रश्रोत्राभ्यां कर्णवोदे दनीमधरकण्ठे पशुष्ककण्ठेन चित्तं मन्याभिः अदितिज्ञे शीर्ष्णा निर्वेतिनिर्जर्जल्येन शीर्ष्णा सङ्क्रोशैः प्राणान् रेष्मानज्ञस्तुपेन मशकाण्डे शैरीन्द्रज्ञस्वपसावहेन बृहस्पतिज्ञे शकुनिषादेन कूर्माणि शभैराक्रमणज्ञस्थूराभ्यामृक्षलाभिः कपिञ्जलानि जवञ्जङ्गाभ्यामध्वानं बाहुभ्याञ्जां लीलेनारण्यमग्निमाधिरुभ्यां पोषणं दोर्भ्यमश्विनाग्नेसाभ्याज्ञरुद्रज्ञरोराभ्याम् अग्नेः पक्षतिर्वायोर्निपक्षतिरिन्द्रस्य तृतीया पाञ्चतुर्थी आदित्यै पञ्चमीन्द्राण्यै षष्ठी मरुताग्ने सप्तमी बृहस्पतेरष्टमी अर्यं नो नवमी चतुर्दशमीन्द्रस्यैकादशी वरुणस्य द्वादशी यमस्य त्रयोदशी इन्द्राज्ञोः पक्षतिः सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया सोमस्य चतुर्थी निर्वृत्त्यै पञ्चम्यै सोमयोः षष्ठी सर्पानाग्सप्तमी विष्णोरष्टमी पूष्णो नवमी त्वष्टुर्दशमीन्द्रस्यैकादशी वरुणस्य द्वादशी यम्यै त्रयोदशी द्यावा पृथिव्योर्दक्षिणं पार्श्वं विश्वेषां देवानामुत्तरं मरुताग्नस्कन्धा विश्वेषां देवानां प्रथमाकीटसार्द्राणां द्वितीयादित्यानां तृतीया वायोः पुच्छमग्निशोमयोर्वासदौ कृञ्चौ श्रोणिभ्यामिन्द्रा बृहस्पति ऊरुभ्यामित्रा वरुणा अल्गाभ्यामाक्रमणग्रस्थोराभ्यां बलङ्कुष्टाभ्यां पोषणं वनिष्ठुनान्धाहीन्स्थूलगुदया सर्पाङ्गुदाभिर्विहृत आन्त्रैरपोवस्त्रिना वृषणमाण्डाभ्या ज्ञशेपेण प्रजाज्ञेतसाचाशान् वित्तेन प्रदरान् वायुना कूष्माञ्च कपिण्डैः इन्द्रस्य क्रोडोदित्यै पाजस्यञ्जत्रवोदित्यै भसते जीमूतान्हृदयोपसेनान्तरिक्षं पुरीतता नभ उदर्येण
चक्रवातौ मतस्नाभ्यां दिवं मृक्काभ्यां गिरीन् राशिभिः उपरान् प्लीन्हा वल्मीकान् ग्लौमभिर्ग्लौभिर्गुल्मान् हिराविस्रवन्तीः हृदान् कुक्षिभ्याज समुद्रमुदरेण वैश्वानरं भस्मना विभेदिन्नाभ्या धृतज्ञरसेनापो योष्णानीचीर्विप्रभृणीहारमोष्मनाशीनं वसया पृष्वा अश्रुभिः ह्रादुनीयर्दोषीकाभिरस्ना रक्षाद्यसि चित्राण्यङ्गैर्नक्षत्राणि रूपेण पृथिवीं त्वचा जुम्बकाय स्वाहा हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः प्रतिरेक आसीत् सदाधार पृथिवीन्द्यामुते मां कस्मै देवाय हविषाभिधेमा यः प्राणतो निमिषतो महित्वैकयिद्रा जाजगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषाभिधेमा यस्येमे हिमवन्तो महित्वा यस्य समुद्रज्ञरसया सहाहो यस्येमा प्रशिशो यस्य बाहू कस्मै देवाय हविषाभिधेमा यात्मदावदता यस्य विश्व उपासते प्रशिशै यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषाभिधेमा आनो भद्राः क्रतवो यन्तु विश्वतो लब्धासो अपरीतास बुद्भिदाः देवानो यथा सदमिद्वृथे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मतिर्जो यतान् देवानाग्रातिरभिनो निवर्ततां देवानाग्रसख्यमुपासेदिमा वयं देवानायुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहूमहे वयं भगं मित्रमदीचिन्दक्षमश्रिधम् अर्यमनं वरुणग्रे सोममश्विना सरस्वतीनः सुभगामयस्करते तन्नो वातो ओमयो भुवा तु भेषजं तन्नाता पृथिवी तत्पिता द्यौः तद्ग्रावानः सोमसुतो ओमयो भुवस्तदश्विना शृणुतं जिष्ण्या युवम् तमीशानञ्जगतस्तस्थुषस्पतिं धियं जिन्वमवासे होमहे वयम् पूषानो यथा वेद सामसद्वृधे रक्षिता पायुरदब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु कृशदश्वामरुतः पृश्नीमादरश्वभय्यावानो विदथेषु जग्मयः अग्निजिह्वामनवः सूरचक्षसो विश्वे नो देवा अवसादमन्यः भद्रं कर्णे विशृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवाग्यसस्तनोभिर्व्यसेम देवहीतं यदायुः शतमिन्नु शरदो अन्ति देवा यत्रा नश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मद्यारीर्षतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् मानो मित्रो वरुणो अर्यमायुरिन्द्ररिभुक्षा मरुतः परिक्षन् यद्वाजिनो देव
प्रजातस्य सप्ते प्रवक्ष्यामो विदथे वीर्याणि यन्निर्निधारेण सा प्रावृतस्य रातिङ्गृभीतां मोकतो नयन्ति सुप्राङ्गजो मे यद्विश्वरूप इन्द्रापोष्णः प्रियमप्येति पाथाः एष चारः पुरो अश्वेन वाजिना पूष्णो दारुणीयते विश्वदेव्यः अभिप्रियं यत्पुरोणाशमर्वदा त्वष्टेदेनज्ञसौश्रवसाय जिन्वति यद्ध विश्वमृतुसो देवयानन्तिर्मानोषाः पर्यस्वन्नयन्ति अत्रापोष्णः प्रथमो भागयेति यज्ञम् देवेभ्यः प्रतिवेदयन्नजः होताध्वर्युरावया अग्निमिन्धोग्रावग्राभउदसग्रस्तासु विप्रः तेन यज्ञेन स्वरं कृतेन स्विष्टेन भक्षणा आवृणध्वम् योपौरस्का उतये योपवाहाश्च शालये अश्वयोपायतक्षति ये चार्वते पचनज्ञ सम्भरन्त्युतो तेषामभिगोर्त्यन्नयन्वतो उपप्रागात् सुमन्मेधायिमन्न देवानामासा उपवीतपृष्ठः अन्वेनं विप्रार्षयो मदन्ति देवानां पुष्टे च कृमासु बन्धुम् यद्वाजिनो धाम सन्तानमर्वतो याशीर्षण्यार्शनार्जूरस्य यद्वाधास्य प्रभृतमास्ये तृणज्ञ सर्वाता ते अपि देवेष्वस्तु यदश्वस्य प्रविशो मक्षिकाश यद्वा स्वरोऽस्वधीतौ रिक्तमस्ति यद्धस्तयोश्चमितुर्यन्नखेषु सर्वाता ते अपि देवेष्वस्तु यदुवद्यमुदरस्यापवाति य आमस्य क्रविशो गन्धो अस्ति सुकृता तच्छमितारः कृण्वन्तोतमेतज्ञशुतपाकम् पचन्तु यत्ते गात्रादग्निना पच्यमानादभिशोलन्निहतस्यावधावति मा तद्भूम्या मा श्लेषन्मातृणेषु देवेभ्यस्तदुषद्भ्यो रातमस्तु ये वाजिनम् परिपश्यन्ति पक्वयै माहुः सूरभिर्निर्हरेति ये चार्वतो माग्स भिक्षामुपासत उतो तेषामभिगोर्त्यन्नयन्वतु यन्नेक्षणम् मार्गस्पचन्या उखायाया पात्राणि योष्ण आसेचनानि ओष्मन्याभिधाना चरोणामङ्काश्रोणाः परिभोषन्त्यश्वम् मात्वाग्निर्ध्वनये धूमगन्धिर्मोखा ब्राजन्त्यभिविक्तजगृः इष्टं वीतमभिगोर्तं वषट्कृतन्तं देवासः प्रतिगृह्णन्त्यश्वम् निक्रमणं निषदनं विवर्तनं यच्च पद्वी समर्वतः यच्च पपो यच्च घासिं जघास सर्वाता ते अपि देवेष्वस्तु यदश्वाय वास उपसृणन्त्यधिवासय्याहिरण्यान्यस्मै सन्दानमर्वन्तं पद्मीशं प्रिया देवेश्वायामयन्ति इमानुकम्भुवनाशीषधामेन्द्रश्च विश्वे च देवाः आदित्येन्द्रः सगणो मरुद्धिरस्मभ्यं भेषजाकरते यज्ञं च नस्तन्वं च प्रजां च आदित्येन्द्रः सहसीषधाति अग्ने त्वन्नो अन्तमबुतत्राता शिवो भवावरोच्याः वसोरग्निर्वसुस्रवा अर्चानक्षिद्युमत्तमग्नेरैन्द्राः तन्त्वातो ज्येष्ठ
tishthati divasumnaya nunami mahe sakibhya. Iti kanna samhitayam saptavimsho dhyayah.